पश्यन्तु मित्राणि, का आगतवती अत्र इति। एका सुन्दरी मार्जारी आगतवती अस्ति। एतस्यै अहं क्षीरान्नं दत्तवती। अहं स्पृशामि वा इति भीत्या एषा खादन्ती अस्ति। यदि अहं स्पृशामि तर्हि एषा निश्चयेन भीत्या धावति। एषा प्रतिदिनम् अस्माकं गृहं परितः अटति, परन्तु कदापि समीपे न आगतवती। प्रायः अद्य अतीव बुभुक्षिता स्यात्, अतः समीपे आगत्य खादन्ती अस्ति। एषा प्रसूतवती इति दृश्यते, परन्तु कति शावकान् प्रसूतवती, कुत्र ते सन्ति इति अहं न जानामि। खादित्वा पुनः किमपि अस्ति वा इति अन्वेषणं कुर्वती अस्ति। पश्यन्तु, अत्रैव उपविष्टवती एषा। पुनः खादितुं किमपि दास्यामि वा इति अत्रैव प्रतीक्षां कुर्वती अस्ति। एतस्याः लघुनिद्रापि अभवत् इदानीं। पुनरेकवारं पातुं क्षीरं दत्तवती अहं। पीत्वा एषा आनन्देन गतवती, परन्तु अत्र चलचित्रं नास्ति।